भगवो ब्रह्मेति अधीहि भगवो ब्रह्मेति। ओम श्रीगुरुभ्यो नमः। श्रीगुरुभ्यो नमः। तृतीयाध्याये तृतीयः पादः। सर्ववेदान्तप्रत्ययं चोदनाद्यविशेषात् इति सूत्रम्। सर्ववेदान्तप्रत्ययं चोदनाद्यविशेषात्। ततः अधीहि भगवो ब्रह्मेति इति वक्तव्यं वा अधीहि भगवो ब्रह्म इति तावन्मात्रं वक्तव्यं वा? ब्रह्मेति इत्येव। यथा श्रुतिवाक्यं तथैव। तथैव अस्ति। अतः व्याख्यातं विज्ञेयस्य ब्रह्मणः तत्त्वं विज्ञेयस्य ब्रह्मणः तत्त्वं व्याख्यातम् इति कैश्चिदधिकरणैः तत्पदलक्ष्यार्थः निरूपितः। प्रकृतैतावत्वम् उभयलिङ्गाधिकरणम् एतैः एतादृश अधिकरणैः ब्रह्मणः तत्त्वं व्याख्यातम्। इदानीं तु प्रतिवेदान्तं विज्ञानानि भिद्यन्ते न वा इति विचार्यते। प्रतिवेदान्तं नाम उपनिषत्सु उपनिषद्भेदेन ब्रह्मविषयकानि विज्ञानानि भिद्यन्ते न वा इति। इत्युक्ते विजातीयानि विज्ञानानि। अस्याम् उपनिषदि एकविधः उपदेशः, अन्यस्याम् उपनिषदि अन्यादृशः उपदेशः इत्येवं भवति न वा इति विचारः क्रियते। अन्यद्विशिष्टं स्वरूपं तत्र एवम् अन्यादृशं विज्ञानं नाम विषयभेदेन विज्ञानभेदः वक्तव्यः। विज्ञानस्य तु स्वरूपेण भेदो नास्ति, परन्तु विषय एव विलक्षणः इति एका शङ्का सम्भाव्यते इति। तथा नास्ति इति निर्णेतुम् इदम् अधिकरणम् आरभ्यते इति वक्तव्यं। परन्तु तदानीं शङ्का भवति, ननु विज्ञेयं ब्रह्म पूर्वापरादिभेदरहितम् एकरसं पूर्वापरादिभेदरहितम् इत्युक्ते अपूर्वम् अनपरम् इत्यादि श्रुत्या पूर्वापरादिभेदरहितम् एकरसं सैन्धवघनवत् अवधारितं। सैन्धवघनवत् एकरसमिति अवधारितं। ब्रह्मस्वरूपे वैलक्षण्यं किमपि नास्ति इति उक्तम् इदानीं। तत्र कुतः विज्ञानभेदाभेदचिन्तावतारः? न हि कर्मबहुत्ववत् ब्रह्मबहुत्वमपि वेदान्तेषु प्रतिपिपादयिषितमिति शक्यं वक्तुं नैव शक्यं। तत्र कर्मणां वैजात्यं वर्तते इति कृत्वा कर्मविधिषु इयं चिन्ता क्रियते, कर्मभेदः अस्ति वा न वा इति। ज्योतिष्टोमयागापेक्षया दर्शपूर्णमासयागः अन्यः। एवं विधाः अनेके यागाः अनेकानि कर्माणि अधिष्ठार्थं विहितानि वर्तन्ते। तत्र कैश्चित् भेदकहेतुभिः कर्मभेदः वर्तते वा न वा इति चिन्ता वर्तते द्वितीयाध्याये जैमिनीये द्वितीयाध्याये कर्मभेदविचारः। तत्र कानिचित् प्रमाणानि प्रदर्शितानि च वर्तन्ते। तैः प्रमाणैः कर्मणां भेदाभेदविचारः कर्तुं शक्यते। परन्तु अत्र तु ब्रह्मविज्ञानस्य कर्मस्थाने किं भवति? ब्रह्मविज्ञानं। तस्य भेदो वा अभेदो वा इति विचारस्य अवकाशः एव नास्ति। अभेद एव इति निर्णीतं। कुतः अभेदः इत्युक्ते विषय ऐक्यात्। विषयश्च एकरूपं ब्रह्म इति निर्णीतम् इति। न च एकरूपे ब्रह्मणि अनेकरूपाणि विज्ञानानि सम्भवन्ति इति। विषयस्य एकत्वात् विज्ञानस्य वैजात्यं वक्तुं न शक्यते। विज्ञानम् उत्पद्यमानं भिन्नं भवतु, परन्तु समानविषयकं वैजात्यं वक्तुं न शक्यते। न हि अन्यथा अर्थः अन्यथा ज्ञानम् इति अभ्रान्तं भवति। अर्थस्तु अन्यथा वर्तते, ज्ञानम् अन्यथा भासते इत्युक्ते तद् भ्रान्तिज्ञानमित्येव भविष्यति। अन्यदन्यथा गृह्यते इति स्यात् खलु। यदि वेदान्तेषु विज्ञानानि ब्रह्मविषयकाणि विज्ञानानि भिद्यन्ते, परन्तु ब्रह्म एकरूपम् इत्युक्ते इमानि विज्ञानानि भ्रान्तिरूपाणि भवन्ति इति भविष्यति। तथा तत्तु नेष्यते इति। न हि अन्यथा अर्थः अन्यथा ज्ञानम् इति अभ्रान्तं भवति, किन्तु भ्रान्तमेव भवति इति। यदि पुनः एकस्मिन् ब्रह्मणि बहूनि विज्ञानानि वेदान्तेषु वेदान्तान्तरेषु इति वा पाठः, अथवा वेदान्तेषु प्रतिपिपादयिषितानि तेषाम् एकम् अभ्रान्तं भ्रान्तानि इतराणि इति वा वक्तव्यम्। एकं विज्ञानं प्रमात्मकम्, अन्यत् सर्वं भ्रमात्मकम् इति वक्तव्यम्। अथवा अनाश्वासप्रसङ्गः, अथवा कुत्रापि इदं निर्णयो नास्ति इति वा स्यात्। तस्मात् न तावत् प्रतिवेदान्तं भेदः आशङ्कितुं शक्यते। एतादृश आशङ्कायाः एव अवकाशो नास्ति।
तस्मात् अधिकरणारम्भः व्यर्थः इति शङ्का एव न भवति। इत्युक्ते वेदान्त विज्ञानानि भिद्यन्ते इति पूर्वपक्षः, न भिद्यन्ते इति सिद्धान्तः कर्तव्यः। अयं पूर्वपक्षः असङ्गतः। सिद्धान्तः सङ्गतो वा इत्युक्ते सिद्धान्तोऽपि व्यर्थः। यतोहि नाप्यस्य चोदनाद्यविशेषात् अभेदः उच्येत। तत्र यदि अभेदः इति साधनीयं तर्हि कर्मकाण्डे यैः हेतुभिः कर्मणः ऐक्यं साधितं, कर्मणः ऐक्यं, कुत्रचित् कर्मणः ऐक्यं नाम कुत्रचित् कर्मणः भेदः, कुत्रचित् कर्मणः ऐक्यं। तत् कथं भवति सः विचारः इत्युक्ते द्वितीयाध्याये कर्मभेदः इत्युक्तं मया, जैमिनीये द्वितीयाध्याये कर्मभेदविचारः। कर्मणः भेदकाः हेतवः तत्र निरूपिताः। के ते इति चेत् शब्दान्तरम्, अभ्यासः, सत्यं वदामि, शब्दान्तरम्, अभ्यासः, गुणः, संज्ञा, संख्या, प्रकरणान्तरम् इति 6 प्रमाणानि। संक्षेपेण उच्यते चेत् शब्दान्तरं नाम धात्वर्थभेदः अथवा धातुभेदः अथवा धात्वर्थभेदः। यजति, जुहोति, ददाति इत्यादि यदा धातुभेदः धात्वर्थभेदः जायते तदानीं धात्वर्थभेदवशात् भिन्नं कर्म, दानापेक्षया होमः अन्यत् कर्म, होमापेक्षया यागः अन्यत् कर्म, एवं रूपेण कर्मणां भेदः ज्ञायते इति। एवं गुणात् कर्मभेदः इत्युच्यते। गुणात् कर्मभेदो नाम अन्यस्मिन् कर्मणि अनिविशमानः गुणः, गुणो नाम अनिविशमानः गुणः। उत्पत्तिशिष्टकर्म द्रव्यावरोधः इत्यादिकम् उच्यते खलु। तस्मिन् कर्मणि एकं द्रव्यम् उपदिष्टं, पुनः तस्मिन् कर्मणि इदं द्रव्यं निवेष्टुं न शक्यते, तर्हि एतत् द्रव्यविशिष्टं कर्म कर्मान्तरमेव भवति इति निर्णयः क्रियते। क्वचित् एवं भवति अनिविशमानः निवेष्टुम् अशक्यः, अङ्गत्वेन तत्र द्रव्यं वा देवता वा। प्रसिद्धम् उदाहरणं किमुच्यते इत्युक्ते तप्ते पयसि दध्यानेति सा वैश्वदेव्यामीक्षा वाजिभ्यो वाजिनम् इति उक्तम्। इदानीं वैश्वदेवयागे तप्ते पयसि आमीक्षा द्रव्यं प्राप्तम्, इतः परं तस्य द्रव्याकाङ्क्षा नास्ति, तर्हि वाजिभ्यो वाजिनं वाजिनद्रव्यकं यागान्तरमेव, तत् कर्मान्तरमेव, अस्य प्रतिपत्तिभूतं कर्मान्तरम् इति उच्यते। तर्हि वाजिनद्रव्यम् अस्यैव यागस्य इति नापेक्ष्यते, तस्य तु द्रव्यान्तरं प्राप्तं, तर्हि वाजिनम् इति द्रव्यं द्रव्यान्तरं तत् पूर्वस्मिन् कर्मणि अनिविशमानं निवेष्टुम् अशक्यं। तस्मात् तत् वाजिनद्रव्यविशिष्टं वाजिभ्यो वाजिनम् इत्यनेन वाक्येन कर्मान्तरं विधीयते इति निर्णयः क्रियते। इदं गुणात् कर्मभेदः इत्यस्य उदाहरणम्। अभ्यासात् कर्मभेदः इत्यपि उच्यते। अभ्यासो नाम अविशेषविधिपुनश्रवणम् इति। इत्युक्ते एकमेव कर्म पुनः पुनः न विधातव्यम्। एकमेव कर्म पुनः पुनः विधातुं शक्यते वा? नापेक्षते, वाक्यं व्यर्थं भवति। तस्मात् अभ्यासः आवृत्तिः। तर्हि एकस्यामेव शाखायां यदा आवृत्तिः श्रूयते समानं किमपि वैलक्षण्यं विना यदा वाक्यान्तरं भवति तर्हि तेन वाक्येन तदेव कर्म न विधातव्यम् इति कृत्वा तेन वाक्येन कर्मान्तरं विधीयते इति उच्यते। एवं विद्वान् अमावास्यां यजते इत्यादि वाक्यानि तत्र उदाहृतानि। उदाहरणे इदानीं न गच्छामि, तत्र अधिकं वक्तव्यं किञ्चित् अस्ति, मास्तु। विषयस्त्वयमेव, यदा एकमेव विषयं पुनः पुनः वदेत् तदा कर्मान्तरमिति वक्तव्यम्, अन्यथा वाक्यस्य वैयर्थ्यं भवति इति। इदं कदा इत्युक्ते एकस्यां शाखायां, वेदस्य अनेकाः शाखाः भवन्ति, भिन्नभिन्नशाखासु पुनश्रवणं भवति चेत् दोषो नास्ति। कुतः? तत्र पौनरुक्त्यदोषो नास्ति, अन्यथा पौनरुक्त्यदोषः। भिन्नभिन्नशाखायां यदा पठ्यते तदा पौनरुक्त्यदोषो नास्ति। कुतो नास्ति इत्युक्ते अधिकारिणः भिन्नाः, एतच्छाखाध्यायिनः अन्ये, तच्छाखाध्यायिनः अन्ये इति स्थिते तत्र पौनरुक्त्यदोषो नास्ति। तदानीं तदेव कर्म इति वक्तुं शक्यते, नो चेत् कर्मभेदः इत्युक्तम्। नाम
अन्यशाखाध्यायिना शाखान्तरम् अध्येतुं न शक्यते वा? अध्येतुं न शक्यते इति न अध्येतव्यम् इति नियमो नास्ति किल शाखान्तराध्ययने विरोधः कोऽपि नास्ति परन्तु अध्येतव्यम् इत्यपि नियमोऽपि नास्ति प्रत्यवायपरिहाराय शाखान्तरम् अध्येतव्यम् इति नास्ति स्वशाखा एव अध्येतव्या तर्हि त्रयोऽपि वेदाः अध्येतव्याः मया शाखा उक्ता भोः वेदत्रयं न एकस्यैव वेदस्य शाखाभेदः तर्हि शाखान्तरं नाम स्वस्य वेदस्य या शाखा परम्परागता सैव अध्येतव्या न तु शाखान्तरम् अध्येतव्यम् इत्यपि अस्ति खलु तदेव तर्हि अतएव तर्हि शाखान्तरे पठने दोषो नास्ति अधिकारः एव नास्ति इति अन्यस्य खलु अधिकारः एवं सत्यं सत्यम् एवं शाखारण्डः इति मीमांसायामेव तथा किमपि तत्र मया श्रुतम् शाखान्तरपठनेन प्रत्यवायः इति किमपि नोच्यते तथा किमपि वक्तुं न शक्यते नाधीयते सामान्यतः नाधीयते तावदेव परन्तु कदा उच्यते वेदान्तरं यदि किञ्चित् अधिकं पठितुं शक्यते तर्हि वेदान्तरं पठनीयम् इत्येव नियमः वेदान्तरं परित्यज्य शाखान्तरं न पठनीयम् इत्यस्ति इदानीं यजुर्वेदीयः नाम तैत्तिरीयशाखाम् अधीत्य ततः परं माध्यन्तनशाखाम् अध्येतुं निषेधः कोऽपि नास्ति किमर्थं निषेधः परन्तु निषेधः नास्ति इति भाति निषेधस्य मीमांसायाम् एकस्मिन् अधिकरणे अयं विचारः आगतः शाखारण्डः इति तस्य नामापि कृतम् इति मया श्रुतम् तत् किं भवति स्वशाखां परित्यज्य शाखान्तरपठने दोषः उक्तः स्वशाखां परित्यज्य शाखान्तरपठने दोषः उक्तः अस्तु एवञ्च शाखाभेदेन पौनरुक्त्यम् इति दोषो नोच्यते भिन्न एव खलु सः इदानीं लौकिकन्याय एव अयं लौकिकन्याय एव एक एव विषयः एकत्र उच्यते पुनः अन्यत्रापि स एव विषयः उच्यते इत्युक्ते दोषो नास्ति अन्ये श्रोतारः भवन्ति चेत् स एव विषयः तेन न अवगतं चेत् पुनः वक्तव्यम् अन्यथा तमेव दृष्ट्वा पुनः पुनः वक्तव्यं वा नापेक्षते खलु लौकिकन्यायः तद्वत् अत्र एकस्यां शाखायां पुनः पुनः उक्तिरस्ति तर्हि कर्मान्तरम् इति वक्तव्यम् इति इदम् अभ्यासात् कर्मभेदः इत्युच्यते इदं सर्वं ज्ञातव्यम् अत्र अस्मिन् अधिकरणे अयं विषयः ज्ञातव्यः इति कृत्वा एव उच्यते व्याख्यानेषु भवति यतः कर्मभेदकानि यानि प्रमाणानि तान्यादाय एव अत्र विचारः कर्तव्यः अस्ति कर्मभेदकानां प्रमाणानां स्थितिः कीदृशी इत्येव वदन्नस्मि इदानीम् अभ्यासः त्रयमुक्तं मया इदानीं शब्दान्तरात् कर्मभेदः गुणात् कर्मभेदः अभ्यासात् कर्मभेदः अनन्तरं संख्याश्रवणं तिस्र आहुतिर्जुहोति इत्यादिस्थले तिस्रः आहुतयः इति संख्या श्रुता खलु तर्हि कर्मणि श्रुता या संख्या सा कर्मभेदं बोधयति इति एवञ्च तिस्रः आहुतयः भिन्नाः इति ज्ञातुं शक्यन्ते संख्यया कर्मभेदः अनन्तरं संज्ञा इत्युक्ते अथैष ज्योतिः अथैष विश्वज्योतिः अथैष सर्वज्योतिः इत्येवं संज्ञाः एकस्य यागस्य अनेकाः संज्ञाः नापेक्ष्यन्ते तर्हि यदा संज्ञा भिन्ना भिन्ना श्रूयते तत्र कर्मान्तरम् इति निर्णेतुं शक्यते इति अत्र अथैष ज्योतिः ज्योतिः इति एकस्य यागस्य नाम अनन्तरं विश्वज्योतिः सर्वज्योतिः इत्येवं नामानि विशेषणं नास्ति संज्ञा इत्युक्ते विशेषणं न पुनः संज्ञा इति निर्णीतं चेत् पुनः तत्र अवयवार्थे तात्पर्यं नास्ति अतः तस्य अङ्गं समर्प्यते इति नास्ति अवगम्यते खलु अतः संज्ञा इति निर्णीतं संज्ञा चेत् एकस्य अनेकाः संज्ञाः नापेक्ष्यन्ते अतः संज्ञान्तरश्रवणेनापि कर्मभेदः निर्णेतुं शक्यते अत्र अपवादाः अपि भवन्ति उत्सर्गाः इदानीम् उच्यन्ते अनन्तरं प्रकरणान्तरं भिन्ने प्रकरणे यदा श्रूयते तदा कर्मान्तरम् इति ज्ञायते यथा अत्र अग्निहोत्रं जुहोति इत्यस्य अग्निहोत्रस्य तत्र भिन्ने अन्यस्मिन् कर्मणि कौण्डपायिनाम् अयने मासम् अग्निहोत्रं जुहोति इति श्रुतं कौण्डपायिनाम् अयनम् इत्येकः सत्रयागः तस्मिन् प्रकरणे मासम् अग्निहोत्रं जुहोति इति श्रुतं तत्र मासकालविशिष्टं किञ्चित् अग्निहोत्रं श्रुतम् इदम् अग्निहोत्रं प्रसिद्धम् अग्निहोत्रं न
नित्याग्निहोत्रिणां यद् अग्निहोत्रं तन्न इदं कर्मान्तरमिति निर्णीतं प्रकरणान्तरात् कर्मान्तरम् इति निर्णीतम् एवञ्च जातं वा एवं समानधर्मकं कर्मान्तरमिति निर्णीतम् एवञ्च कर्म शब्दान्तरात् गुणात् संज्ञया अनन्तरं किं जातम् अभ्यासात् प्रकरणान्तरात् संख्यया कर्मभेदः एवं रीत्या कर्मभेदकानि प्रमाणानि आदाय मीमांसकाः कर्मणां भेदं निरूपयन्ति क्वचित् अभेदं च निरूपयन्ति तदपि द्वितीयाध्याये चतुर्थे पादे अधिकरणद्वयमस्ति तत्र एकम् अधिकरणम् अभेदं निरूपयितुम् अभेदः कुत्र शाखाभेदेन यदा पुनश्रवणं तत्र अभेद एव भेदो नास्ति तदेव कर्म यदेव अग्निहोत्रम् एकस्यां शाखायां पठितं तथैव शाखान्तरेपि पुनः पठितुं शक्यते तस्यामेव शाखायां विशिष्य तत्रैव प्रकरणे यदि वर्तते तर्हि कर्मान्तरमिति वक्तव्यम् इत्येवं रूपेण तत्र कर्मकाण्डे विचाराः वर्तन्ते इति संक्षेपेण ज्ञातव्यम् अत्यन्तं संक्षेपेण तावदेव अस्य विस्तरेण विचारस्तु तत्रैव द्रष्टव्यः अस्तु इदानीम् एतादृशप्रमाणानि आदाय भेदो वा अभेदो वा इति चिन्तनीयं कस्य ब्रह्मविज्ञानस्य ब्रह्मविज्ञानं तु ब्रह्मविषयकं ज्ञानं ब्रह्म च एकरूपम् इति निर्णीतं तर्हि तद्विज्ञानविषये इदानीं ज्ञानम् इत्यनेन आपादज्ञानमेव भवति किम् आपादज्ञानं तत् पश्यामः प्रथमतः तदेव न निर्णीतं किं ज्ञानमिति ब्रह्मविषयकम् आपातज्ञानं वा भवतु निष्कृष्टं ज्ञानं वा भवतु वाक्यात् जायमानं ब्रह्मविषयकं सत्यं ज्ञानम् अनन्तं ब्रह्म इति ब्रह्मविषयकं विज्ञानं खलु जायते इदम् अन्यस्मिन् उपनिषदि अन्यस्याम् उपनिषदि आनन्दो ब्रह्म इत्युक्ते इदम् अन्यत् ब्रह्म इति उच्यते वा ब्रह्मविषयकं विज्ञानान्तरम् इत्युच्यते वा एवं रीत्या विचारः कर्तव्यः परन्तु अत्र विज्ञानभेदो वर्तते अथवा अभेदो वर्तते इति कथं साधनीयं चोदनाद्यविशेषात् अभेदः इति वक्तव्यं चोदनायाः विशेषो नास्ति इत्युक्त्वा अभेदः साधनीयश्चेत् तदपि न सम्भवति कुतः अत्र चोदना एव नास्ति नाप्यस्य चोदनाद्यविशेषात् अभेदः उच्येत कुतः ब्रह्मविज्ञानस्य अचोदनालक्षणत्वात् धर्मः खलु चोदनालक्षणः ब्रह्मविज्ञानं तु चोदनालक्षणं नास्ति प्रवर्तकं वाक्यं चोदना इति उच्यते ब्रह्मविषयिणी चोदना इति उच्यते शब्दः भवति परन्तु प्रवर्तकं वाक्यमिति नास्ति बोधकं वाक्यं तावदेव तस्मात् कर्मकाण्डे यथा चोदना इत्युच्यते तद्वत् वेदान्तेषु चोदना इति ब्रह्मविषयकचोदना इत्येव न वक्तव्यम् अविधिप्रधानैः वस्तुपर्यवसायिभिः ब्रह्मवाक्यैः ब्रह्मविज्ञानं जन्यते अवोचद आचार्यः तत्तु समन्वयादित्यत्र पश्यन्तु ब्रह्मविज्ञानं जन्यते तावदेव कीदृशैः वाक्यैः अविधिप्रधानैः विधिप्रधानैर्वाक्यैर्न विधिभिन्नैरेव वाक्यैः ब्रह्मवाक्यानि तु विधायकानि न भवन्ति इत्युक्तं वस्तुतात्पर्यकाणि वाक्यानि सिद्धब्रह्मवस्तुब्रह्मबोधकानि पराणि भवन्ति ब्रह्मविज्ञानं जायते तावदेव तत्तु समन्वयादित्यत्र निरूपितं तत् कथम् इमां भेदाभेदचिन्ताम् आरभते इति अस्मिन् अधिकरणे या शङ्का सा एव न घटते इत्येवं प्रश्नः तदानीं तदुच्यते सगुणब्रह्मविषया प्राणादिविषया च इयं विज्ञानभेदाभेदचिन्ता इति अदोषः इति अत्र किमपि नास्ति ब्रह्मविषयकम् उपासनं विहितं वर्तते खलु तत्र तद्विषये अयं विचारः क्रियते न तु ब्रह्मस्वरूपविषयकं वाक्यं तदादाय विचारो न क्रियते अत्र ब्रह्मणः स्वरूपं वस्तुगत्या स्वरूपं तात्विकं स्वरूपम् एकं भवतु परन्तु तद्विषयकानि उपासनानि सगुणब्रह्मोपासनानि अनेकानि विहितानि वर्तन्ते खलु तानि वाक्यानि विधिवाक्यान्येव भवन्ति उपासना विधिर्भवति अतः तादृशवाक्यानि पुरस्कृत्य इदानीं भिन्नम् उपासनं वा अभिन्नं वा इत्येव इदानीं विचारः आरभ्यते तत्र सगुणब्रह्मविषया प्राणादिविषया च इयम् उभयथा ब्रह्मविषयकानि उपासनानि अनेकानि विहितानि तद्भिन्नविषयकानि प्राणादिविषयकाण्यपि उपासनानि उपनिषत्सु तत्र विहितानि भवन्ति तेषाम् उपासनानां भेदः कुत्र अभेदः कुत्र इत्येव विचारः अस्मिन् पादे पूर्णतया क्रियते मुख्यो विषयः अयमेव इदं तु कर्तुं शक्यते अत्र हि
कर्मवत् उपासनानां भेदाभेदौ सम्भवतः यथा कर्मणां भेदः अभेदः क्वचित् भेदः क्वचित् अभेदः इत्येतत् सम्भवति तद्वदेव कर्मणामपि सम्भवति उपासनानामपि सम्भवति कर्मवदेव च उपासनानि दृष्टफलानि अदृष्टफलानि च उच्यन्ते क्रममुक्तिफलानि च कानिचित् सम्यक् ज्ञानोत्पत्तिद्वारेण उपासनानि उच्यन्ते तेषु एषा चिन्ता सम्भवति किं प्रतिवेदान्तं विज्ञानभेदः आहुस्वित् न इति तत्र पूर्वपक्षहेतवस्तावत् उपन्यस्यन्ते पूर्वपक्षहेतवः इत्युक्ते सर्वत्र विज्ञानानाम् उपासनानां भेद एव इति वस्तुगत्या कुत्र इयं चिन्ता प्रसरति इत्युक्ते एकमेव उपासनम् एकमेव इत्युक्ते एकविध एकच्छायया एव उपासनम् एकस्याम् उपनिषदि वर्तते यथा इदानीं पञ्चाग्निविद्या इति एकम् उपासनमस्ति इदम् उपासनं छान्दोग्योपनिषद्यपि दृश्यते बृहदारण्यकोपनिषद्यपि दृश्यते तर्हि छान्दोग्ये विद्यमाना पञ्चाग्निविद्या अन्या बृहदारण्यके विद्यमाना अन्या इति वक्तव्यं वा एवं भिन्ना इति वक्तव्यम् इति पूर्वपक्षः भिन्ना न इति सिद्धान्तः तावानेव विषयः अन्यत् किमपि नास्ति एवं दहरविद्या इति अस्ति दहरविद्या इति उपासनं छान्दोग्येऽपि अस्ति बृहदारण्यकेऽपि अस्ति एवं रीत्या एतादृशसन्दर्भेषु विचारः आरभ्यते तत्र पूर्वपक्षहेतवस्तावत् उपन्यस्यन्ते नाम्नस्तावत् भेदप्रतिपत्तिहेतुत्वं प्रसिद्धं ज्योतिरादिषु इदं मया उक्तं नाम्ना कर्मभेदः इति संज्ञाभेदात् कर्मभेदः इति अथैषज्योतिः अथ विश्वज्योतिः सर्वज्योतिः इत्यत्र प्रसिद्धं कर्मकाण्डे अस्ति च अत्र वेदान्तान्तरविहितेषु विज्ञानेषु अन्यदन्यन्नाम वेदान्तान्तरविहितेषु भिन्नभिन्न उपनिषत्सु विधीयमानानि यानि उपासनानि तत्र नामभेदः वर्तते तैत्तिरीयकं वाजसनेयिकं कौथूमकं कौशीतकं शाकटायनकम् इति उपासनानां व्यवहारः समाख्या भिन्ना वर्तते तत्र तत्र शाखायां विहितानि उपासनानि उपनिषदः नाम खलु इदं कौशीतकं न तत् सत्यम् उपनिषदां नाम आदाय उपासनस्य नाम अपि भिन्नं व्यवह्रियते इति कैः व्यवह्रियते इत्युक्ते इदानीम् उपासकाः न सन्ति इति कृत्वा सः व्यवहारः इदानीं तथा समाख्या न प्रचारे नास्ति परन्तु वर्तते इति तथा रूपभेदोऽपि कर्मभेदस्य प्रतिपादकः प्रसिद्धः रूपभेदः इत्युक्ते गुणात् कर्मभेदः गुणभेदः मया उक्तमेव वैश्वदेव्यामिक्षा वाजिभ्यो वाजिनम् इत्येवमादिषु अस्ति च अत्र रूपभेदः अत्रापि रूपभेदः अस्ति तद्यथा केचिच्छाखिनः पञ्चाग्निविद्यायां षष्ठम् अपरम् अग्निम् आमनन्ति अपरे पुनः पञ्चैव पठन्ति इत्यस्ति केचिच्छाखिनः तत्र पञ्चाग्निविद्यायां पञ्च अग्नयः पठिता खलु अत्र बृहदारण्यके छान्दोग्ये च कश्चन भेदः वाजसनेयीनां छन्दोगानां च द्युपर्जन्यपृथिवी पुरुषयोषितः अग्नयः समानाः एव वाजसनेयीनां तु अन्यो अग्निः अपि तस्य अग्निरेवाग्निः इत्यादिना पुनराम्नायते इति वाजसनेयिनः इत्युक्ते बृहदारण्यकशाखायाम् इत्यर्थः वाजसनेयिनां पठन्ति इत्युक्ते बृहदारण्यके वर्तते इत्यर्थः किं वर्तते पञ्च अग्नयः उभयत्रापि समानाः पञ्चाग्निविद्यायाम् अग्नित्वेन सम्यक् अयं प्रश्नः समीचीनः कर्मणि अङ्गम् इति उच्यते द्रव्यं देवता वा अङ्गम् अत्र तु उपासनायाम् इदम् अङ्गं वा इत्युक्ते उपासनायां यः विषयः स एव इदानीम् अङ्गम् इति व्यवह्रियते उपासनायाम् अङ्गं कर्मणि यथा द्रव्यं देवता च अङ्गं तद्वत् उपासनास्वरूपे किं वर्तते उपासनायाः सविषयकचित्तवृत्तिः खलु उपासना तर्हि यस्य उपास्यत्वं तत्सर्वं तत्र अङ्गम् इति तत् रीत्या समानरीत्या योजनीयम् एवञ्च इदम् उपास्यम् इत्युच्यते पञ्चाग्नयः अयम् अग्नित्वेन चिन्तनीयः द्विलोकः अग्नित्वेन चिन्तनीयः तर्हि द्विलोकः एकः अग्निः इत्युक्ते द्विलोकः अग्नित्वेन चिन्तनीयः इत्यर्थः तस्मात् अग्निः अत्र उपास्यः इत्यस्य अर्थः अयमेव तदादाय अयं प्रश्नः क्रियते तर्हि अत्र किं जातं बृहदारण्यकोपनिषदि अन्योपि कश्चन अग्निः षष्ठः अग्निः श्रूयते तर्हि इदं कर्मान्तरम् उपासनान्तरमेव छान्दोग्ये विहितात् उपासनापेक्षया
विहितादपेक्षया अन्यदेव तदेव उच्यते अपरे पुनः पञ्चैव पठन्ति अपरे इत्युक्ते छन्दोगाः पञ्चैव अग्नीन् पठन्ति तथा प्राणसंवादादिषु केचित् ऊनान् वागादीन् आमनन्ति प्राणसंवादः इति विधानार्थम् एकं प्रकरणं तत्र संख्यायां वैलक्षण्यं दृश्यते केचित् शाखिनः ऊनान् वागादीन् आमनन्ति ऊनान् न्यूनान् इत्यर्थः ऊनान् नाम न्यूनान् न्यूनसंख्याकान् वागादीन् वागादीनि इन्द्रियाणि न्यूनसंख्याकानि आमनन्ति केचित् अधिकान् तथा धर्मविशेषोऽपि कर्मभेदस्य संख्याभेदात् उपासनाभेदः तथा धर्मविशेषोऽपि कर्मभेदस्य प्रतिपादकः आशङ्कितः कारीर्यादिषु धर्मभेदोऽपि कर्मभेदस्य प्रतिपादकः आशङ्कितः कारीर्यादिषु इष्टिषु धर्मविशेषः अङ्गविशेषः इत्यर्थः आशङ्कितः शाखान्तराधिकरणपूर्वपक्षसूत्रे कारीर्यादिष्वपि वाक्यान्यधीयानैस्तैत्तिरीयाः भूमौ भोजनमाचरन्ति न आचरन्ति अन्ये धर्मभेदः इत्यस्य वैलक्षण्यं किमित्युक्ते अत्र गुणात् कर्मभेदः इत्युक्तं खलु तदपेक्षया इदानीं धर्मभेदः इत्यस्य अध्येतृधर्माः अनुष्ठातॄणां केचन विशेषाः उक्ताः सत्यं तत् कर्मकारीरीष्टिं ये कुर्वन्ति तेषां केचन अनुष्ठातॄणां केचन आचारविशेषाः कुत्रचित् सः उक्तः कुत्रचित् नोक्तः अयमेव धर्मभेदः इत्यनेन विवक्षितम् अत्र व्याख्याने वर्तते कारीरिवाक्यान्यधीयानाः अत्र वस्तुगत्या कारीरीष्टिं ये कुर्वन्ति इत्यपि नोक्तं कारीरिवाक्यान्यधीयानाः तैत्तिरीयाः यदि पठन्ति कारीरिवाक्यं यदि पठन्ति तर्हि भूमौ भोजनम् आचरन्ति तत्काले भूमौ भोजनम् अन्ये न आचरन्ति अन्यशाखीयाः न आचरन्ति एवम् आचारे विशेषः इदमेव अत्र धर्मभेदः इत्यनेन उक्तम् अस्ति च अत्र धर्मविशेषः अत्रापि एवं धर्मविशेषः वर्तते इति उपासनायां किं यथा आथर्वणिकानां शिरोव्रतमिति आथर्वणिकानां शिरोव्रतम् इति एकं व्रतं कथं आथर्वणिकानां शिरोव्रतम् इत्युक्ते आथर्वणिकाः यदा अत्र तेषामेव येषां ब्रह्मविद्यां वदेत शिरोव्रतं विधिवद्यैस्तु चीर्णम् इति उपनिषद्देव वर्तते आथर्वणिकानाम् अक्षरविद्यायां शिरस्य अङ्गारपात्रावधारणाख्यं शिरोव्रतमाम्नाथम् अन्येषां तु नाम्नाथम् इति अक्षरविद्या इति वर्तते उपासना तस्य उपासनस्य अनुष्ठानकाले आथर्वणिकाः अथर्वणशाखीयाः किं कुर्युः शिरसि अग्निधारणम् इत्येकं व्रतं कुर्युः तेषां तथा कर्तव्यमिति अन्येषां उपासकानां न आवश्यकम् इति वर्तते इति एतदादाय तर्हि तस्याम् उपनिषदि विहितम् इदम् अक्षरोपासनम् अन्यत् यत्र एतादृशं शिरोव्रतं नोक्तं तत्र अन्यत् इत्यवगन्तव्यम् इति एतत् सर्वं पूर्वपक्षः यथा आथर्वणिकानां शिरोव्रतमिति एवं पुनरुक्त्यादयोपि भेदहेतवः यथासम्भवं वेदान्तेषु योजयितव्याः इति पुनरुक्तिः अभ्यासात् कर्मभेदः इत्युक्तं तद्वदेव अत्रापि अभ्यासो भवति उक्तस्यैव पुनः पुनः कथनं तर्हि उपासनेषु उपासनाभेदः तत्र वर्तते इत्यवगन्तव्यम् इत्येवं पूर्वपक्षे प्राप्ते तस्मात् प्रतिवेदान्तं विज्ञानभेद एव इति इत्युक्ते सर्वत्र वेदान्तेषु विज्ञानभेद एव इति पूर्वपक्षः सिद्धान्तस्तु कः इत्युक्ते कुत्रापि भेदो नास्ति इति न एते भेदहेतवो न भवन्ति तर्हि कुत्र भेदः कथं वक्तव्यः इति विषये अग्रे अनेकानि अधिकरणानि वर्तन्ते इदानीम् एवं प्राप्ते ब्रूमः सर्ववेदान्तप्रत्ययं चोदनाद्यविशेषात् इति सूत्रम् अत्र सर्ववेदान्तप्रत्ययानि विज्ञानानि तस्मिन् वेदान्ते तान्येव भवितुमर्हन्ति कुतः चोदनाद्यविशेषात् इति अत्र वस्तुगत्या पूर्वमीमांसायां कर्मणां भेदम् आशङ्क्य अभेदः यः समर्थितः इत्युक्तं द्वितीयाध्याये चतुर्थपादे
तत्र ये हेतवः ते एव अत्रापि पूर्वपक्षे हेतवः ते एव सिद्धान्तेपि हेतवः इत्युक्ते विचारस्तु समानः पूर्वमीमांसायां कर्मविषये यद्विचारितं तदेव इदानीम् उपासनाविषये क्रियते इत्येव विचाररीतिस्तु समाना तथापि किमर्थं तर्हि विचार्यते इत्युक्ते अत्र किञ्चित् अधिकाशङ्का भवति इति चोदनादिकम् अत्र नास्ति इति कृत्वा किञ्चित् अधिकाशङ्का कथञ्चित् उद्भावनीया अधिकाशङ्का कथम् इति पुनः एकवारं दृष्ट्वा वदामि अधिकाशङ्का वक्तव्या एका सर्ववेदान्तप्रत्ययानि विज्ञानानि तस्मिन् वेदान्ते तानि तान्येव भवितुमर्हन्ति सूत्रार्थं योजयन्ति अत्र सर्ववेदान्तप्रत्ययम् इति सूत्रं वर्तते शब्दः प्रत्ययम् इत्युक्ते प्रतीयते प्रत्ययः विज्ञानानि प्रतीयमानानि इत्यर्थः प्रतीयमानानि इत्यर्थे प्रत्ययशब्दः प्रत्ययो नाम प्रतीयते इति प्रत्ययः प्रतीयमानम् इत्यर्थः कर्म प्रत्ययस्य ज्ञानस्य विषयः प्रतीयमानानि विज्ञानानि विधीयमानानि इत्यर्थः प्रतीयते विधीयते उपासनाविधिवाक्येन विधीयमानानि विज्ञानानि भिन्नानि न भवन्ति इति उत्सर्गतः भिन्नानि न भवन्ति यदा एकस्यां शाखायां छान्दोग्ये पञ्चाग्निविद्या पठिता बृहदारण्यकेपि पठिता चेत् तदेव इदं विज्ञानं तदेव इदम् उपासनम् इति यदा प्रत्यभिज्ञा च जायते तर्हि ईषदीषद् वैलक्षण्यमात्रेण उपासनं भिन्नम् इति न वक्तव्यं तदेव उपासनमिति वक्तव्यम् इति सिद्धान्तः क्रियते अयम् अर्थः सूत्रात् कथं लब्धः इत्युक्ते सूत्रे सर्ववेदान्तप्रत्ययानि इति बहुवचने प्रयोक्तव्ये सर्ववेदान्तप्रत्ययम् इति एकवचनं प्रयुक्तम् एकवचनप्रयोगेण सूत्रकारः सूचयति अत्र एकत्वम् अत्र साध्यम् इति एकत्वं सर्ववेदान्तबोधितम् उपासनम् एकम् अभिन्नत्वं साध्यं तद् अर्थात् सूच्यते सूत्रकारेण सर्ववेदान्तप्रत्ययम् इति एकवचनघटितं सूत्रं कुर्वता सूत्रकारेण अभेदसाधनायैव सूत्रं प्रणीतम् इति सूच्यते सर्ववेदान्तप्रत्ययानि यानि विज्ञानानि तस्मिन् वेदान्ते तानि तान्येव भवितुमर्हन्ति कुतः चोदनाद्यविशेषात् आदिग्रहणेन शाखान्तराधिकरणसिद्धान्तसूत्रोदिताः अभेदहेतवः इह आकृष्यन्ते आदिग्रहणेन शाखान्तराधिकरणं नाम पूर्वमीमांसायां द्वितीयाध्याये चतुर्थपादे कर्मणां शाखाभेदेन भेदो नास्ति शाखाभेदमात्रेण भेदो नास्ति इत्येतत् समर्थनाय यदधिकरणम् उक्तं तस्मिन् अधिकरणे ये हेतवः उक्ताः ते इह आगृह्यन्ते अभेदहेतवः इह आगृह्यन्ते संयोगरूपचोदनाख्याविशेषात् इत्यर्थः सूत्रं तत्रत्यं सूत्रं संयोगरूपचोदनाख्याविशेषात् संयोगः रूपं चोदना आख्या तेषाम् अविशेषात् इत्यर्थः इति एकैकं व्याख्यानं करोति एकैकस्य व्याख्यानं भवति यथा एकस्मिन् अग्निहोत्रे शाखाभेदेपि पुरुषप्रयत्नः तादृश एव चोद्यते जुहुयादिति अतः अग्निहोत्रम् एकम् इति एकस्यां शाखायाम् अग्निहोत्रं जुहोति अन्यस्यामपि शाखायां जुहोति इत्येव अस्ति तर्हि पुरुषप्रयत्नः समानः ज्ञायते जुहुयात् जुहुयात् इति अनेन तत्र ऐक्यमुक्तम् एवं यो ह वै ज्येष्ठं च श्रेष्ठं च वेद इति वाजसनेयिनां छन्दोगानां च तादृश्येव चोदना इत्युक्ते उपासनाविधायकवाक्यं समानाकारं यदा दृश्यते तर्हि समानं विज्ञानं जायते इति उपासनम् एकमेव इति निर्णेतव्यं प्रयोजनसंयोगोऽप्यविशिष्ट एव प्रयोजनसंयोगः ज्येष्ठश्च श्रेष्ठश्च स्वानां भवति इति प्रयोजनसंयोगो इत्युक्ते प्रयोजनसम्बन्धः फलसम्बन्धः संयोगशब्देन फलसम्बन्धः उक्तः ज्येष्ठश्च श्रेष्ठश्च स्वानां भवति इति फलमुक्तं यः एवम् उपासनं करोति ज्येष्ठः भवति अन्येषाम् अपेक्षया उत्कृष्टो भवति इत्येवं किमपि फलमुक्तं तदपि अत्रापि तदेव रूपमप्युभयत्र तदेव विज्ञानस्य यदु तज्ज्येष्ठश्रेष्ठादिगुणविशेषणान्वितं प्राणतत्त्वम् इति प्राणस्य तत्त्वं
ज्येष्ठं श्रेष्ठम् एवं रूपेण उपासनीयं ज्येष्ठत्वेन श्रेष्ठत्वेन च प्राणः चिन्तनीयः इत्युक्तम् इदमपि उभयत्रापि समानमेव यथा च द्रव्यदेवते यागस्य रूपम् एवं खलु यागस्य द्वे रूपे द्रव्यञ्च देवता च द्रव्यदेवते यागस्य रूपमिति केन अभिप्रायेण उच्यते रूप्यते अनेन रूप्यते निरूप्यते एवं विज्ञेयं रूपं विज्ञानस्य इदं पूर्वं पृष्टं किल कर्मणः रूपं नाम अङ्गं विज्ञानस्य उपासनस्य रूपं नाम किं यद् उपास्यं तदेव विज्ञेयं रूपं विज्ञानस्य विज्ञानं नाम इदानीम् उपासनरूपस्य विज्ञानस्य किं रूपं विज्ञेयमेव विज्ञेयं विषयः स एव रूपं तेन हि तत् रूप्यते समाख्यापि सैव प्राणविद्या इति तस्मात् सर्ववेदान्तप्रत्ययत्वं विज्ञानानां सर्ववेदान्तप्रत्ययत्वं नाम सर्ववेदान्तेषु एकरूपेण प्रतीयमानत्वं विज्ञानानां कदा इत्युक्ते एते यदा एकरूपाः भवन्ति संज्ञा एका चिन्तनीयाः विषयाः समानाः प्रयत्नः समानः धात्वर्थः जुहुयात् जुहुयात् एकरूपेण चिन्तनीयत्वम् उच्यते उपासीत इत्येव भवति एवं रूपेण प्रयत्नः एकविधः सत्यं प्रयत्नः एकविधः इत्युक्ते प्रयत्नस्य वैजात्यं कर्मणः वैजात्येन किल भवति पचति पठति इत्यत्र पचति इत्यत्र पाकानुकूलप्रयत्नः विजातीयः पाठानुकूलप्रयत्नापेक्षया एवं किल जुहुयात् ददाति इत्युक्ते प्रयत्नः भिन्नः तद्वदत्र अस्ति वा इत्युक्ते नास्ति उपासनं तदपि उपासनम् इदमपि उपासनम् एवञ्च प्रयत्नः समानः यत्र अवगम्यते रूपं समानम् अवगम्यते संज्ञा समाना अवगम्यते एवञ्च अनेके अभेदहेतवः तदेव इदमुपासनम् इत्येवं प्रत्यभिज्ञाजनकाः भूयांसः अंशाः यत्र सदृशाः भवन्ति तत्र अल्पीयसाम् अंशानां वैजात्ये सत्यपि उपासन ऐक्यमेव इदमेव अत्र निर्णीयते अन्यत् किमपि नास्ति अस्य अधिकरणस्य सिद्धान्तः अयमेव ज्ञायते खलु शाखाभेदेन उपासनस्य भेदो वा अभेदो वा इत्युक्ते क्वचित् भेदो वक्तव्यः क्वचित् अभेदो वक्तव्यः कुत्र अभेदः इत्युक्ते यत्र अनेके अंशाः समानाः भवन्ति तदेव इदम् उपासनम् इति प्रत्यभिज्ञां जनयन्ति तस्यां दशायां प्रत्यभिज्ञायाः सत्त्वे केचन अंशाः स्वल्पाः भिन्नाः दृश्यन्ते चेदपि उपासनभेदो नास्ति उपासनम् एकमेव इति निर्णयः इदानीं क्रियते तदर्थमेव अधिकरणं समाख्यापि सैव प्राणविद्या इति अस्यां प्राणविद्यायाम् उच्यते एवं पञ्चाग्निविद्या वैश्वानरविद्या शाण्डिल्यविद्या इत्येवमादिषु योजयितव्यम् इत्युक्ते छान्दोग्येपि पञ्चाग्निविद्या इत्येव व्यवहारः बृहदारण्यकेपि तथैव एवं छान्दोग्येपि शाण्डिल्यविद्या इत्येव व्यवहारः बृहदारण्यकेपि तथैव एवं रीत्या ये तु नामरूपादयो भेदहेत्वाभासाः नामभेदः रूपभेदः अस्ति इति कुत्रचित् उक्तं किल ते वस्तुगत्या भेदकाः न भवन्ति किन्तु भेदहेत्व आभासाः भेदहेतवः इति पूर्वपक्षिणा उक्तं ते भेदहेतवो न भेदहेत्व आभासाः ते प्रथमे एव काण्डे नाम्ना स्यात् चोदनाभिधानत्वात् इत्यारभ्य परिहृताः तत्रापि ते भेदहेतवः न भवन्ति पूर्वमीमांसायां न भवन्ति तदेव तत्रापि निर्णीतम् एते भेदहेतवो न भवन्ति कर्मणां प्रतिभिज्ञा यत्र जायते तत्र एते सन्ति चेदपि भेदो न भवति भेदो न वक्तव्यः इति भेदहेतूनाम् इदानीं ये भेदहेतवः तत्र प्रदर्शिताः तेषां निराकरणं किं लिखितं भाष्यकारैः नाम्ना स्यात् चोदनाभिधानत्वात् इत्यारभ्य परिहृताः ते एव प्रथमे एव काण्डे ते परिहृताः इत्युक्ते पूर्वमीमांसायां न नाम्ना स्यात् चोदनाभिधानत्वात् इति शाखान्तराधिकरणसिद्धान्तसूत्रान्तर्गतं कौधूमककाठक व्याख्याने पठन्नस्मि कौधूमककाठकादि नाम्नाम् अग्निहोत्रादि भेदकता निराकरणार्थं सूत्रम् इति तत्र शाखान्तराधिकरणम् इत्यस्ति
पूर्वमीमांसायां तत्रत्यं सूत्रमिदं तत्रैव परिहारः दत्तः इति उच्यते स एव परिहारप्रकारः अत्रापि अस्माभिः अनुसन्धेयाः भवन्ति तदेव उच्यते इह अपि कञ्चित् विशेषमाशङ्क्य परिहरति भेदान् नेति चेत् न एकस्यामपि एकस्यामपि भेदः नास्ति एकस्यामपि उपासनायां भेदो एते अंशभेदाः यद् वैलक्षण्यनिरूपणाय भवता उद्भाविताः तेषाम् एकस्यामपि उपासनायां सम्भवो वर्तते स्वल्पवैलक्षण्यमात्रेण उपासनायाः भेदो न भवति यथा कर्मणां भेदो न भवति कुतः स्वल्पं वैलक्षण्यम् उपदेशकाले सम्भाव्यते इत्येव स्वल्पं वैलक्षण्यं सम्भाव्यते इति अङ्गीक्रियते भेदान् नेति चेन्न एकस्यामपि स्यादेतत् सर्ववेदान्तप्रत्ययत्वं विज्ञानानां गुणभेदात् नोपपद्यते गुणादिभेदात् नोपपद्यते इति पूर्वपक्षिणा उक्तं किल तथा हि तेषां परिहारो वक्तव्यः तदर्थम् इदानीं सूत्रं तथा हि वाजसनेयिनः पञ्चाग्निविद्यां प्रस्तुत्य षष्ठम् अपरम् अग्निमामनन्ति पूर्वपक्षनिरूपणकाले उक्तं पञ्चाग्निविद्यायां बृहदारण्यके षष्ठः एकः अग्निः अधिकः पठ्यते तस्य अग्निरेव अग्निर्भवति इत्यादिना छन्दोगास्तु तं न आमनन्ति छन्दोगास्तु तं न वदन्ति पञ्चसङ्ख्यया एव ते उपसंहरन्ति अथ ह य एतान् एवं पञ्च अग्नीन् वेद इति विशिष्य तत्र उक्तम् इति येषाञ्च स गुणोऽस्ति तेषाञ्च येषाञ्च नास्ति कथम् उभयेषाम् एका विद्या उपपद्येत एकत्र अधिकः अग्निः अस्ति अन्यत्र नास्ति इत्युक्ते कथं विद्या एका इति कथं वक्तुं शक्यते न चात्र गुणोपसंहारः शक्यते प्रत्येतुं पञ्चसङ्ख्याविरोधात् इति इदानीं गुणोपसंहारक्रियताम् इति प्रश्नः गुणोपसंहारपादः इत्येव अस्य पादस्य नाम गुणोपसंहारः इत्युक्ते उपसंहारशब्दस्य सङ्ग्रहः इत्यर्थः एकत्रीकरणं यदा कर्मणः ऐक्यं निर्णीयते कर्मकाण्डेपि एवमेव कर्मणः वा उपासनस्य वा ऐक्यं यदा निर्णीयते तर्हि किञ्चित् वैलक्षण्येन उपदेशः भवति इति मन्यतां तदा किं कर्तव्यम् अन्यत्र पठितम् अत्र योजनीयम् एकत्र एकं श्रुतम् अन्यत्र न श्रुतम् इति मन्यतां यत्र न श्रुतं तत्र अन्यत्र श्रुतं सङ्ग्राह्यम् इति उच्यताम् इदानीं क्लेशो नास्ति आग्नेयं चतुर्थः करोति तन्न सः उपसंहारः सः अन्यः सः एकवाक्यतां स्वीकृत्य आग्नेयं चतुर्धा करोति पुरोडाशं चतुर्धा करोति इत्यत्र सामान्यतः श्रुतस्य विशेषे उपसंहारः इति सः तथा न तत्र किं भवति वाक्यद्वयं मिलित्वा एकवाक्यतां प्राप्य किं भवति आग्नेयं पुरोडाशं चतुर्धा करोति इत्यत्र तात्पर्यं गमयति तावदेव इदं तथा न अत्र किं भवति एकमेव उपासनं छान्दोग्ये वर्तते पञ्चाग्निविद्या इति बृहदारण्यकेपि अस्ति बृहदारण्यके छान्दोग्ये अविद्यमानः एकः अग्निः अधिकः पठ्यते वा अस्तु छान्दोग्ये अपि तदपि स्वीक्रियताम् तत्रापि षडग्ने सत्यं समीचीनं तदेव समीचीनम् उदाहरणं तदेव तत्र तेजसः एव सृष्टिः आकाशस्य इदानीम् इदमपि सृष्टिप्रकरणं छान्दोग्ये सृष्टिप्रकरणं तैत्तिरीयेपि सृष्टिप्रकरणं तर्हि अन्यत्र श्रुतम् अत्र सङ्गृह्यते खलु इदमेव तद्वदेव अत्रापि उपासनम् एकम् इति यदा निर्णीयते तर्हि एकत्र अश्रुतम् अन्यत्र श्रुतस्थलात् सङ्गृह्यताम् इत्युक्ते अत्र पूर्वपक्षी वदति एवं सङ्ग्रहः कर्तुं शक्यते चेत् समीचीनं परन्तु तथा क्रियते चेत् विरोधो भवति पञ्चसङ्ख्याविरोधात् पञ्च अग्नीन् वेद इति विशिष्य उक्तं अस्मिन् प्रकरणे छान्दोग्ये पञ्च अग्नीन् पठित्वा तूष्णीं स्थितमिति न पञ्च अग्नीन् वेद इति विशिष्य उक्तं तत्रापि तर्हि विरोधो भवति पञ्चाग्नीन् इत्युक्ते षडग्नि तत्र नास्ति
अत्र पञ्च अग्नीन् वेद इत्यस्ति तर्हि षष्ठः अग्निः व्यावर्त्यते किल तस्मात् असतिबाधके खलु अन्यत्र श्रुतस्य अन्यत्र उपसङ्ग्रहः कर्तुं शक्यते अत्र बाधकं वर्तते इति तथा प्राणसंवादे ज्येष्ठादन्यत् चतुरः प्राणान् वाक् चक्षुश्रोत्रमनांसि छन्दोगाः आमनन्ति श्रेष्ठादन्यान् चतुरः प्राणान् चत्वारः अन्ये प्राणाः वाक् चक्षुश्रोत्रमनांसि श्रेष्ठप्राणः इत्युक्ते मुख्यप्राणः अत्र पञ्चवृत्तिः प्राणः तदपेक्षया अन्ये प्राणाः वाक् चक्षुश्रोत्रमनांसि इन्द्रियरूपाः प्राणाः ते अपि उपासनासन्दर्भे उपास्यत्वेन तत्र उक्ताः वर्तन्ते वाजसनेयिनस्तु पञ्चममप्यापनन्ति रेतो वै प्रजातिः प्रजायते प्रजया पशुभिर्य एवं वेद इति रेतः इति इतोपि एकम् अग्निं न प्राणं पश्यन्तु छान्दोग्योपनिषदि प्राणसंवादः इति एकम् उपासनं तत्र मुख्यप्राणापेक्षया वाक् चक्षुश्रोत्रमनांसि उक्तानि अत्र तु बृहदारण्यके रेतः इति एकम् अधिकम् उक्तम् एतावदेव तर्हि इदं भिन्नं तदुपासनं भिन्नम् इदमुपासनं भिन्नम् आवापोद्वापभेदाच्च वेद्यभेदो भवति आवापोद्वापभेदः तत् आवापो नाम सङ्ग्रहः उद्वापो नाम त्यागः तत्र एकम् अधिकम् उच्यते अत्र एकं न्यूनं वर्तते इदमेव भेदकं विद्याभेदो वेद्यभेदो भवति वेद्यभेदाच्च विद्याभेदः द्रव्यदेवताभेदादिव यागस्य इति आवापोद्वापभेदाच्च वेद्यभेदो भवति इत्युक्ते आवापोद्वापः शब्दाभ्यां विधायकवाक्ये पाठः विधायकवाक्ये अधिकतया पाठः अस्ति चेत् आवापः वर्तते पाठो न वर्तते चेत् उद्वापः वर्तते तदनुसारेण वेद्यं ज्ञायते वेद्यम् अनुसृत्य ज्ञानम् अस्माभिः उपासनं कीदृशमिति निर्णीयते इति चेत् तत्र समाधानं नैषदोषः यतः एकस्यामपि विद्यायां एवं जातीयको गुणभेदः उपपद्यते इति भेदान्नेति चेन्न एकस्यामपि सूत्रस्य अर्थः एकस्यामपि विद्यायाम् एवं जातीयको गुणभेदः उपपद्यते भवदुक्तः यः गुणभेदः सः एकस्यां विद्यायाः एकत्वं स्वीकृत्यापि योजयितुं शक्यते योजयितुं न शक्यते चेत् भवदुक्तं स्वीकर्तव्यं परन्तु तथा न यद्यपि षष्ठस्य अग्नेः उपसंहारो न सम्भवति तथापि द्व्युप्रभृतीनां पञ्चानाम् अग्नीनाम् उभयत्र प्रत्यभिज्ञायमानत्वात् न विद्याभेदो भवितुमर्हति पश्यन्तु षष्ठस्य अग्नेः उपसंहारो न सम्भवति तत्र उपसंहारो नाम उपासनार्थं तस्य स्वीकारो मास्तु यः षष्ठः अग्निः श्रुतः तत् स्थाने बृहदारण्यकेपि एकः श्रुतः तस्य उपास्यत्वं मास्तु तावदेव षष्ठः अग्निः अत्र श्रुतः तत्र न श्रुतः न श्रुतः परन्तु उपास्यत्वं त्यज्यताम् यद्यपि षष्ठस्य अग्नेः उपसंहारो न सम्भवति यद्यपि षष्ठस्य अग्नेरित्यादि व्याख्यानं पठामि किञ्चित् अत्र भाष्ये छान्दोग्यवाजसनेयकयोः द्विपर्जन्यादीनां पञ्चानाम् अग्नीनां प्रत्यभिज्ञानात् विद्यैक्ये सिद्धे सति षष्ठस्य अग्नेः षोडशिग्रहणवत् विकल्पो भविष्यति परन्तु स एव व्यवस्थितः वाजसनेयीनां षडग्नयः छान्दोगानां तु न इति ततश्च छान्दोग्यगतस्य अथ य एवम् एतान् पञ्चाग्नीन् वेद इति पञ्चसङ्ख्याम्नानस्य न विरोधः इत्येकः प्रकारः प्रदर्शितः अत्र अनेके विरोधपरिहारप्रकाराः प्रदर्श्यन्ते इदानीं प्रथमतः एकः प्रकारः प्रदर्श्यते विकल्पो भवतु इति तत्र पञ्चाग्निविद्या विकल्पः अतिरात्रे षोडशिनं गृह्णाति इति एकस्यां शाखायां वर्तते न गृह्णाति इति अपरस्यां शाखायां वर्तते एतावता अतिरात्रं भिन्नम् इत्युच्यते वा नोच्यते खलु एवं सम्भवति इति विकल्पः इति ततुल्यन्यायेन यथा एकस्यां शाखायां ग्रहणं वर्तते अन्यत्र ग्रहणं नास्ति इत्युक्तं विकल्पेन परिहारः कृतः अतिरात्रस्य एकत्वं स्वीकृत्यापि
ग्रहणाग्रहणयोर्विकल्पः उक्तः खलु तद्वद् अत्रापि अत्र तु व्यवस्थितविकल्पः तत्र तु अव्यवस्थितविकल्पः अव्यवस्थितविकल्पो नाम यथेच्छं कश्चित् षोडशीग्रहणं कर्तुम् इच्छति सः करोति कश्चित् नेच्छति न करोति अत्र तथा न अत्र तु ऐच्छिकविकल्पो नास्ति किन्तु व्यवस्थितविकल्पः इत्युक्ते तत्र बृहदारण्यकशाखीयाः वाजसनेयिनः यदा इदमुपासनं कुर्वन्ति तदा षष्ठस्यापि अग्नेः उपासनं कर्तव्यं छान्दोग्याः यदा इदमुपासनं कुर्वन्ति तदा तैः न कर्तव्यम् उपासनम् एकं वा एकमेव एवं कल्पयितुं शक्यते अवगतं खलु तस्मात् उपासनस्य भेदो मास्तु यद्यपि षष्ठस्य अग्नेः उपसंहारो न सम्भवति तथापि द्युप्रभृतीनां पञ्चानाम् अग्नीनाम् उभयत्र प्रत्यभिज्ञानसमानत्वात् न विद्याभेदो भवितुमर्हति इत्युक्ते प्रत्यभिज्ञायां सत्यां प्रथमतः विद्यैक्यं निर्णेतव्यं विद्यैक्यनिर्णयानन्तरं न हि षोडशीग्रहण अग्रहणयोर् अतिरात्रो भिद्यते तेन न्यायेन अतिरात्रो नैव भिद्यते खलु तद्वदेव विकल्पः आश्रयणीयः इति एकः परिहारप्रकारः अनन्तरं पठ्यते अपि च षष्ठोऽग्निः छन्दोगैः तं प्रेतं दिष्टम् इतोऽग्नय एव हरन्ति इति मया पूर्वं किञ्चित् उपास्यत्वमेव मास्तु इत्युक्तं खलु मया प्रथमतः तथा व्याख्यातं तत्र सः अन्तिमपक्षः मया यदुक्तं तदपि सम्यगेव परन्तु सः अन्तिमपक्षः प्रकारत्रयम् इदानीम् उच्यते विकल्पः इत्येकः परिहारप्रकारः उपासनस्य एकत्वं स्वीकृत्यापि विकल्पेन विरोधपरिहारः कर्तुं शक्यते अथवा अन्यदुच्यते किम् इत्युक्ते यदि अत्र सूक्ष्मेक्षकया परीक्ष्यते तर्हि षष्ठः अग्निः उभयत्रापि उक्तः वर्तते भवता किमुक्तं छान्दोग्ये षष्ठः अग्निः नोक्तः इत्युक्तं तथा न छान्दोग्येपि षष्ठः अग्निः उक्तः इति उच्यते पठ्यतेऽपि च इत्यादिवाक्येन छान्दोग्येऽपि श्मशानाग्निरुपास्यत्वेन आम्नातः इति उभयत्रापि षडग्न्युपासनमेव इति पक्षान्तरं दर्शितम् इति उभयत्रापि षडग्न्युपासनमेव पञ्चाग्निविद्या इति मास्तु षडग्न्युपासनमेव इति एकः पक्षः उभयत्रापि यतः विकल्पपक्षे अष्टदोषदुष्टत्वं भवति अतः विकल्पो मास्तु विकल्पं वारयित्वा यदि सति सम्भवे विकल्पो वारणीयः इति कृत्वा विकल्पपक्षं परित्यज्य उभयत्रापि षडग्नयः उपास्यन्ताम् सत्यं तत्र तात्पर्यं नास्ति इति वक्तव्यं तावदेव अवयुत्यनुवादः इति वक्तव्यम् अवयुत्यानुवादः इति उच्यते मीमांसकैः तत्र सर्वं पञ्च इति षण्णाम् उपलक्षणम् अगत्या तथा निर्णीयते विकल्पपरिहाराय विकल्पस्वीकारे दोषो भवति किल अष्टदोषवारणाय पञ्चाग्निविद्या इति यत्र श्रुतं तत्र पञ्चत्वं षण्णाम् उपलक्षणं पञ्च इति यत् श्रुतं षण्णाम् उपलक्षणं षष्ठसङ्ख्यायाः व्यावर्तकं न षट्टुसङ्ख्यायाः व्यावर्तकं न इति कल्प्यते एवं विरोधपरिहारः अवयुत्यानुवादः इत्युक्ते एकदेशस्य पृथक्करणेन एकदेशमात्रस्य अनुवादः इति इदं मीमांसाशास्त्रे प्रसिद्धः शब्दः अवयुत्यानुवादः इति एकदेशमात्रस्य पूर्णं वक्तव्यं तत्र पूर्णम् अनुक्त्वा एकदेशः उच्यते षड् वक्तव्याः आसन् पञ्च एव उक्तम् एवं रीत्या तर्हि विकल्पपरिहाराय तथा आश्रीयताम् इति तदेव पठ्यतेऽपि च षष्ठोऽग्निः छन्दोगैः तं प्रेतं दिष्टम् इतोऽग्नय एव हरन्ति इति तं प्रेतं दिष्टम् इतः अग्नय एव हरन्ति प्रेतः अग्निः इत्युक्ते श्मशान अग्निः एकः तत्र पठितः तत्र सोऽपि उपास्यत्वेन तत्र किं भवति मृतस्य गतिः खलु चिन्त्यमाना आसीत् पञ्चाग्निविद्यायाम् अयं लोकान्तरं गच्छति लोकान्तरे द्विलोकः गच्छति द्विलोकप्राप्तिरेव आहुतिः इति कल्पनं कृतं द्विलोकात् भोगं भुक्त्वा अनन्तरं पर्जन्यः एकः अग्निः अनन्तरं धूमः वृष्टिः
एवं रूपेण अग्नयः कल्पिताः अग्निः इत्युक्ते होमाधिकरणं होमः इत्युक्ते मुख्यः होमः कोऽपि नास्ति प्राप्तिरेव होमत्वेन कल्प्यते प्राप्तिः होमत्वेन चिन्तनीया तत्र द्विलोकः अग्नित्वेन चिन्तनीयः एवं रीत्या उक्तं तर्हि तस्य द्विलोकादिप्राप्तेः प्रागेव अयं मृतः पुरुषः श्मशानं प्राप्नोति खलु तत्र कश्चन अग्निः ज्वलति खलु अस्य स्थूलशरीरस्य दाहकः कश्चन अग्निः श्मशाने किञ्चित् कर्म कर्तव्यमस्ति सः अग्निः सः अग्निः तत्र प्रविष्टः उपासने अयमेव षष्ठः अग्निः अयमेव अग्निः इत्युक्तं खलु पूर्वं पश्यतु भेदान्नेति चेन्न एकस्यामपि इत्यत्र छान्दोग्यवाक्यम् उदाहृतम् अथः य एतानेवं पञ्चाग्निं तत्र न तस्य अग्निरेव अग्निर्भवति अग्निरेव अग्निर्भवति इत्युक्तं छान्दोग्यवाक्यं छान्दोग्यवाक्यं न बृहदारण्यकवाक्यं वा बृहदारण्यके अग्निरेव अग्निर्भवति इत्युक्तम् अग्निरेव अग्निर्भवति इत्युक्ते कोऽर्थः अयमेव अग्निः अग्निर्भवति इति एकः अग्निः अयम् अस्मिन् लोके प्रसिद्धः वस्तुगत्या यः अग्निः वास्तविकः अग्निः षष्ठः अन्ये सर्वे आरोपित अग्नयः द्विलोकादयस्तु आरोपित अग्नयः अयमेव अग्निः एकः अयमेव नाम वस्तुगत्या यः अग्निः स एव एकः अग्निः इति अवगतं खलु इदमेव बृहदारण्यके उक्तं तस्मिन् स्थाने कः सः इति छान्दोग्ये स्पष्टीक्रियते कः तं प्रेतं दिष्टम् इतो अन्यः इतो अग्नयः एव हरन्ति प्रेताग्निः सः श्मशानाग्निः इत्यर्थः तर्हि उक्तम् उभयत्रापि उक्तमेव अस्ति षष्ठः अग्निः उक्तः इत्येवं रीत्या यदा चिन्त्यते तर्हि किम् एकत्र श्रुतम् अन्यत्र उपसङ्ग्राह्यं तत्र विरोधो नास्ति इति अपरः परिहारप्रकारः विकल्पो मास्तु उभयमपि उपास्यमेव पठ्यतेऽपि च षष्ठोऽग्निः छन्दोगैः तं प्रेतं दिष्टम् इतोऽग्नय एव हरन्ति इति वाजसेनेयिनस्तु साम्पादिकेषु पञ्चस्वग्निषु अनुवृत्तायाः समिद्धूमादिकल्पनायाः निवृत्तये तस्य अग्निरेव अग्निर्भवति तस्मिन् समित् इत्यादि समामनन्ति स नित्यानुवादः इति अत्र व्याख्यानं पठामि वाजसनेयिनस्तु साम्पादिकेषु इत्यादिना छान्दोग्ये वाजसनेयके च पञ्चैव अग्नयः उपास्यत्वेन प्रतिपाद्यन्ते छान्दोग्ये तु तं प्रेतं दिष्टम् इति षष्ठाग्निप्रतिपादनं वाजसनेयके तस्य अग्निरेव अग्निरित्यादि प्रतिपादनं च अनुवादमात्रम् इति पक्षान्तरं दर्शितम् इति अस्य भाष्यवाक्यस्य तात्पर्यार्थः वर्णितः इदानीं तृतीयः प्रकारः उच्यते प्रथमः प्रकारः आसीत् विकल्पेन परिहारः द्वितीयः प्रकारः स उपसंहारः कर्तव्यः इति तृतीयः प्रकारः उपसंहारोऽपि मास्तु पञ्चाग्निविद्या इति समाख्या वर्तते खलु पञ्चाग्निविद्या इति नाम उभयत्रापि तुल्यं छान्दोग्ये यदुपासनं विहितं तत्रापि पञ्चाग्निविद्या इत्येव नाम षडग्निविद्या इति नास्ति पञ्चाग्निविद्या इत्येव नाम उभयत्रापि नास्ति तर्हि पञ्चाग्निविद्या इति नाम्नः औचित्यं परिपालनीयम् अपि च पञ्च अग्नयः इति व्यावर्तकवाक्यम् अवयुत्यनुवादः इति कथञ्चित् नेयम् इत्यपि मास्तु उक्तं किल छान्दोग्ये अथ य एतान् एवं पञ्च अग्नीन् वेद तद् अवयुत्यानुवादः इति पूर्वोक्तरीत्या कथञ्चित् योजनीयमिति मास्तु तर्हि किं कुर्मः इत्युक्ते पञ्चैव अग्नयः उपास्याः उभयत्रापि पञ्चैव अग्नयः उपास्याः षष्ठस्तु अग्निः श्रुतः तावदेव तस्य उपास्यत्वं मास्तु एवञ्च उपास्यत्वं पञ्चानामेव षष्ठस्य तु श्रवणमात्रं तस्य उपास्यत्वं नास्ति इति वा निर्णीयताम् इदानीं सर्वं विकल्पोऽपि परिहृतः गुणोपसंहारश्च मास्तु इति तद् अर्थवादरूपेण योजनीयम् इत्यपि भवति उपासनाप्रकरणे यद्यत् श्रुतं सर्वम् उपास्यं न भवति किम् उपास्यमिति विशिष्य अस्माभिः निर्णेतव्यमस्ति अतः तावदेव इदमत्र भाष्यकारैः उक्तं वाजसनेयिनस्तु साम्पादिकेषु पञ्चस्वग्निषु
साम्पादिकेषु इत्युक्ते कोऽर्थः उपास्येषु इत्यर्थः सम्पादनं नाम उपासनम् इत्यर्थः चिन्तनं साम्पादिकं चिन्त्यम् इत्यर्थः उपास्यं साम्पादिकेषु पञ्चस्व अग्निषु अनुवृत्तायाः नाम पञ्चैव अग्नयः सम्पाद्याः इत्युक्ते चिन्तनीयाः तेषु अनुवृत्तायाः समित् धूमादिकल्पनायाः निवृत्तये समित् धूमादिकल्पना कृता तन्निवृत्तये तस्य अग्निरेव अग्निर्भवति समित् इत्यादि समामनन्ति स नित्यानुवादः इति साम्पादिकेषु अग्निषु अत्र नाम काल्पनिक अग्नयः न विवक्षिताः इति वक्तुं किञ्चित् वाक्यं तत्र छान्दोग्ये वर्तते इदमेव साम्पादिकेषु पञ्चस्व अग्निषु अनुवृत्तायाः समित् धूमादिकल्पनायाः निवृत्तये कल्पनां वारयितुं तस्य अग्निरेव अग्निर्भवति समित् वस्तुगत्या यः अग्निः स एव अग्निः वस्तुगत्या या समित् सा एव समित् इत्यादि समामनन्ति स नित्यानुवादः इति अत्र व्याख्याने किमुक्तं पश्यतु पुनः पठामि वाजसनेयिनस्तु साम्पादिकेषु इत्यादिना छान्दोग्ये वाजसनेयके च पञ्चैव अग्नयः उपास्यत्वेन प्रतिपाद्यन्ते छान्दोग्ये तं प्रेतं दिष्टम् इति षष्ठाग्निप्रतिपादनं वाजसनेयके तस्य अग्निरेव अग्निरित्यादि प्रतिपादनं च अनुवादमात्रम् इति पक्षान्तरं दर्शितं तस्य अग्निरेव अग्निः समित् इति इदं नित्यानुवादः इत्युक्ते पञ्चैव अग्नयः ग्राह्याः षष्ठः अग्निः न ग्राह्यः इत्यस्य सूचकः तदेकवारं प्रकरणं पश्यामि तदा इतोपि स्पष्टीभवति प्रकरणम् एकवारं पश्यामि छान्दोग्ये बृहदारण्यके उभयत्र द्रष्टव्यं तत् मया पुस्तकं स्वीकृत्य अत्र स्थापनीयमिति चिन्तितं न कृतम् अद्य समापयामि अत्र तद् दृष्ट्वा श्वः स्पष्टीकरोमि अग्रे समाप्यते वा? हाँ